गणपतिगुम्हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृणन् श्रुन्नन, शृण्वन्भिः सीदसादनं प्रणो देवि सरस्वती वाचे धीनाम पित्रैव गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओ ॐ गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वर गुरुसाक्षात् परद्ब्रह्मा तस्मै श्रीगुरवे नमः ॐ शान्ति शान्ति शान्तिः उत्तम चरित्र पंचमोध्ययः देवी दूत संवादः ऋषि रुवाच पुरा शुम्भ निशुम्भाभ्यां असुराभ्यां शचीपतेहि त्रैलोक्यं यत्न भागाश्च हृदा मदबलाश्रयात तावे वा सूर्यतां तद्वदधिकारं तथैन्दवम् कौबेर मदयाम्यम च चक्रा च तावेव पवनर्थिं चक्रदुर्वह्नि कर्मजा तदो देव विनुर्धूता भृष्टराज्याः पराजिताः हृदाधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मर्यन्त्यपराजिताम् तयास्माकं वरो दत्तो यथा पत्सु स्मृताखिलाः भवदां नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मदिं देवा हिमवन्दं नगेश्वरं जग्मुस्तत्र ततो देवीं विष्णुमायां देवाऊजो नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियदा प्रणदाय प्रणदास्मदां रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै जैन्दुरूपिण्यै सुखायै सततं नमः कल्याण्यै प्रणदावृत्यै सिद्ध्यै कौर्म्यै नमो नमः नैऋत्यै भूभृदां लक्ष्म्यै शर्वाण्यै ते नमो नमः दुर्गायै दुर्गपरायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अधिसौम्यादिरौद्राय न तास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेदनेत्यभिधीयते नमस्तस्मै नमस्तस्यै नमस्तस्यै नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्तिदा नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमस्तस्य नमः या देवी सर्वभूतेषु जातिरूपे संस्तिदा नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिदा नमस्त्यस्यै नमस्तस्यै नमस्तस्यै नमो नमः या देवी सर्वभूतेषु कान्दिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्य स्यै नमस्तस्यै नमस्तस्यै नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्रि खिलेषु या भूतेषु सततं तस्यै व्याप्त्यै देव्यै नमो नमः चितिरूपेण या कृष्णम् एतद् व्याप्यस्तिदा जगद नमस्तस्यै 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 नमो नमः स्तुधा सुरै पूर्वमभीष्ट संश्रया तथा सुरेन्द्रेण दिनेषु सेविता करोतु स नः शुभ हेदुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः या साम्प्रतं चोद्ध दैत्यतापितैः अस्माभिरीशा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्दिनः सर्वापदो भक्तिविनम्र मूर्तिभिः ऋषिरुवाजा एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमप्याययौतो जाह्नव्या नृपनन्दना सा ब्रवीतान् सुरान् सुभ्रूर्भवद्भिस्तूयतेऽत्र शरीरकोशतश्चास्य समुद्भूता ब्रवीत् शिवा स्तोत्रम् ममैतत् क्रियते दे, शुम्भदैत्यनिराकृतै दे, देवै समेदै दे, समरे निशुम्भेन पराजितैः शरीरकोशाद्य तस्याः पार्वत्या निःसृताम्बिका कौशिकीरी समस्तेषु ततो लोकेषु गीयते तस्यां तु कृष्णा भूत्सापि पार्वती कालिकेदीसमाख्यादा हिमाचलकृताश्रया तदोऽम्बिगां परं देवूपं बिभ्राणां सुमनोहरं ददर्श चण्डो मुण्डश्च भृत्यौ शुम्भनिशुम्भयो ताभ्यां शुम्भाय चाख्यादा सादैव सुमनोहरा काप्यास्ते स्त्रीमहाराजा हासयन्ती हिमाचलं नैव तादृक् क्वचिद्रूपं दृष्टं केनचिदुत्तमं ज्ञायतां काप्यसौ देवी गुह्यतां चासुरेश्वरा श्रीरत्नमति चार्वङ्गीं द्योतयन्ती दिशस्पिशा साधु तिष्ठति दैत्येन्द्रा तां भवान् द्रष्टुमर्हति यानि रत्नानि मणयो गजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे ऐरावतः समानीतो गजरत्नं पुरन्दराद् पारिजादातरुश्चायं तथैवोच्चैश्रवाहयः विमानं हंससंयुक्तमेतत् तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतं यदासीत् वेधसोद्भुतम् निधिरेषमहापद्मा समानीतो धनेश्वराद् किञ्जल्किनि किञ्जल्किनीं ददौ चाप्धिर् माला मालाम् अम्लानपङ्कजं छत्रं देवारुणं गेहे काञ्चनस्रावितिष्ठति तथा स्यन्दनवरो यः पुरासीत् प्रजापदेही। मृत्योरित् हृत्प्रान्दिदा नाम शरी शक्तिरीश त्वया प्रादुस्तव परिग्रहे निशुम्भस्यात् जादाश्च समस्ता रत्नजादयः वह्निश्चापि ददौ तुभ्यम् अग्निशौचे च वासी एवं दैत्येन्द्रयत्नानि त्या चमस्तान्याहृदानि ते त्रिरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यतेर्शिरुवाचा निशमे शुम्भा स तदा चण्डमुण्डयो प्र प्रेषयामास सुग्रीवं दूतं देव्या महासुरम् इति चेदि च वक्तव्या सा गत्वा वचनान् मम यथा चाभ्येदि सम्प्रीत्या तथा कार्यं त्वया लघु स तत्र गत्वा ग्रात्रास्ते शैलोद्देशे दिशोभने सा देवी तां तदः प्राहश्लश्नं मधुरया गिरा दूतवाजा देवी दैत्येश्वरः शुम्भस्त्रैलोक्ये परमेश्वरः दूतोऽहं प्रेषितस्तेन त्वत्सकाशमिहागतः अव्याहदाज्ञा सर्वासु यः सदा देवयोनिषु निर्जिदाखिलदैत्यारिः स यदाः शृणुष्व तत् मम त्रैलोक्यमखिलं मम देवावशानुगाः यज्ञभागानहं सर्वानुपश्नामि पृथक् पृथक् त्रैलोक्येवरत्नानि मम वा वश्यान्यशेषदः तथैव गजरत्नं च हृदं देवेन्द्रवाहनं क्षीरोदमधनोद्भूतम् अश्वरत्नं ममामरैः उच्चैः श्रवससप्त्यं तत् प्रणिपत्यसमर्पितं यानि चान्यानि देवेषु गन्धर्वेषु रगेषु चारत्नभूतानि भूतानि तानि मय्येव शोभने स्त्रीरत्नभूतां त्वां देवी लोके मन्यामहे वयं सा त्वमस्मानुभागश्च यदो रत्नभुजो वयम् मां वा ममानुजं वापि निशुम्भमुरुविक्रमं भज त्वं चञ्जलापाङ्गी रत्नभूतोऽसि वै यतः परमैश्वर्यमधुलं प्राप्स्यदे प्राप्स्यसे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहदां व्रजहारषिरुवाज इत्युक्ता सा तदा देवी गम्भीरान्दस्मिदा जगौ दुर्गा भगवती भद्रा येदं धार्यते जगत् देव्युवाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् त्वयोदिदं त्रैलोक्याधिपतिशुम्भो निशुम्भश्चापितादृशः द्वन्द्वयत् प्रतिज्ञातं मिथ्या तत् तत्क्रियते कथं श्रुतयामल्पबुद्धित्वात् प्रतिज्ञायास्कृता पुरा व्योमां जयति संग्रामे वो मे दर्पं व्यपोहति यो मे प्रतिबलो लोके समे भर्ता भविष्यति तदा गच्छतु शुम्भोऽत्रा निशुम्भो वा महासुरः मां जित्वा किं चिरेणात्र पाणिं गृह्णातु मे लघु दूतौ वाजा अवलिप्तासि मैवं त्वं देवी ब्रूहि ममाग्रदः त्रैलोके कः पुमां स्तिष्ठेदग्रे शुम्भनिशुम्भयो हि अन्येषामपि दैत्यानां सर्वे देवा न वैयुधीं तिष्ठन्ति सम्मुखे देवी किं पुनस्त्री त्वमेगिगा इन्द्राद्या सकला देवास्तस्तुर्येषां न संयुगे शुम्भानीदं कथं तेषां स्त्रीप्रयास्यसि सम्मुखं सा त्वं गच्छ मयैवोक्ता पार्श्वं शुम्भनिशुम्भयो केशाकर्षण निर्धूता गौरवामागमिष्यसि देवि वाचा एवमेतत् बलिशुम्भो निशुम्भश्चादिवीर्यवान् किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा सत्त्वं गच्छ मयैवोक्तम् यदेतत्सर्वमादृतः तदा चक्ष्वा सुरेन्द्राय स च युक्तं करोतु यद् इति स्मार्कण्डेयपुराणे सावर्णिके मन्युन्दरे देवी, देवी दूतसंवादो नाम पञ्चमोऽध्यायः अध षष्टोऽध्यायः धूम्रलोचनवधः ऋषिरुवाजा इत्याकर्ण्यवचो देव्या सू भूतो अमर्षपूरितः समाचष्टसमागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तत्त्वा तत्त्वाक्यं आकर्ण्या सुरराट् तदहा सक्रोधः प्रागद अधिपं धूम्रलोचनं हे धूम्रलोचनाशु त्वं स्वसैन्यपरिवारितः तामानयबलाद्दुष्टां केशाकर्षणविह्वलां तत्परित्राणदः कश्चित् यदि उत्तिष्ठते परः स हन्तव्यो अमरो वापि यक्षो गन्धर्वये वारिरुवाजा ते ज्ञप्तस्तदा शीघ्रं स दैत्योधूमृलोचनः वृदश्चष्ट्या सहस्राणाम् असुराम् असुराणां द्रुतं ययौ स धृत्वा तां ततो देवीं तुहिनाचलसंस्थितां गदा जगादोच्चैः प्रयाहीरी मूलं शुम्भनिशुम्भयो हि न चेत् प्रीत्याद्य भवदी मत् भर्तारमुपैष्यति तदो नयाम्यद्य नयाम्यद्या केशाकर्षणविक्वलां देविवाच दैत्येश्वरेण प्रहिदो बलवान् बलसंवृदः बलान् सिमामेवं तदह ततः किं ते करोम्यहं ऋषिरुवाजा इत्युक्तः सोऽभ्यस्थावत्तामसुरोधूम्रलोचन हुङ्गारेणैव तम्भस्मा सा चकाराम्बिका तथा अधः क्रुद्धं महासैन्यमसुराणां तथाम्बिका ववर्षसायकै तीक्ष्णैस्तथा शक्तिपरश्वतैः तदो धुतसडः कोपात् कृत्वा नादं सुभैव्रवम् पादासुरसेनायां सिंहो देव्या स्ववाहनः कांश्चित्करप्रहारेण दायित्या नास्येन चापरान् आक्रान्त्या चाधरेण्यान् जघानासा नखै नखैकोष्ठानि केसरी तथा ता तलप्रहारेण शिरांसीकृतवान् पृथक् विच्छिन्नबाहुशिरसः कृतास्तेन तथा वरे पभौ जरुधिरमुष्टादन्वेषां धुतकेसरः भाषणेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसरिणा देव्या वाहनेनादि कोऽपि श्रुत्वा तमसु निगतं धूम्रलोचनं देवी केसरिणा ततः चुगोपद इत्याधिपतिः शुम्भुरिदातरः आज्ञापयामासचतौ चण्डमुण्डौ महासुरौ हे चण्डा हे मुण्ड बलै बलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा गत्वा च सा समानीयतां लघु केशेष्वाकृष्य बत्वा वा यदि वः संशयो तदा शेषयुधै स सर्वैरसुरैर्विनिहन्यतां तस्यां हदायां दुष्टायां सिंहे च विनिपादिते शीघ्रमागम्यतां बत्वा गृहीत्वा तामथाम्बिकामिति श्रीमार्कण्डेयपुराणे सावर्णिके मन्ये देवी देवीमाहात्म्य धूम्रलोचनवधो नाम षष्टोऽध्यायः यदक्षरपदभ्रष्टं मात्राहीनं तु यत् भवेत् सर्वं देवा नारायण नमोऽस्तु दे विसर्गबिन्दुमात्राणि पदपादाक्षराणि च चा। नूनानि चातिरिक्तानि शमस्व सा ईश्वरा अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिनिम दा सोऽयमिति मा मत्वा शमस्व सा ईश्वरा अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्षरक्षसा ईश्वरा रक्ष रक्षसा ईश्वरा रक्षरक्षसा ईश्वरा हरिः ओं तत्सत् प्रजाभ्यः परिपालयन्तां न्यायेण मार्गेण महीमहिषा गोब्राह्मणेभ्यः शुभमस्तु नित्यं समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु सुखिनो भवन्तु ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यदे ॐ शान्ति शान्ति शान्तिः आयेन वाजा मनसेन्द्रियर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलम्बरस्य परस्मै नारायणाय समर्पयामि जगदम्बिका समर्पयामि सदाशिवाय यदि समर्पयामि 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 सर्वं समर्पयामि ॐ शान्ति शान्ति शान्तिः